शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्विरतवक्त्राद्या कारिषद्या फलशरं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वरिष्ठनप्तारं शक्तेः कौतमकल्मषं पराशरात्मजं वन्दे सुगतारं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वादिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने तदैव रूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जनसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ओं नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मादशेषेण पावनानि तदर्वजः युधिष्ठिरश्चान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुवन्तत्वं कमर्दन्तः प्राप्नुयुम्मानवा शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सुवन्नाम सहस्रेण पुरुषस्य ततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् सुवन्नमस्यस्य यजमानस्तदेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं येषणे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरतेर्नरसद परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यः किल यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् प्रलयं यान्ति पुनरेव विवक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम तमे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः सीतामाधुर्यं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोः दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनः स्वश्रेति शक्तिः उद्भवः क्षोभनो देव इति परमो मन्त्रः शङ्खभृन्नन्दनी चक्रीतिकीरवं शार्कधन्वा गदाधर इत्यत्रं रथाङ्गपाणि रक्षोभ्यैति नेत्रं त्रितामातामगस्तानेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे रहस्यनामजपे विनियोगः ध्यानं श्रीरोदन्वत्सरेशे श्रीमणिविरतसैवते मौक्तिकानां मालायुक्तासनस्थस्फटिकमणिनिभै मौक्तिकैर्मण्डिताङ्गः शुभ्रैरब्धैरब्धैर्वनिविरतैर्मुक्तपीयूषवशैः आनन्देन कुनीयादरिणगदाशङ्खवाणि मुकुन्दः भूपादौ यस्य नाभिर्वेदसुरनिरश्चन्द्रसूर्यौजनेत्रे कर्णावासात् शिरोद्यौमुखमपि दहनो यस्य वासेयमभिः अन्तःस्थं यस्य विश्वं सुरनरखर्वो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवंशं विष्णुबीजं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौतुभोत्सादिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूकृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं किरीटकुण्डलं सवीरवत्सं सरतीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमं बुधश्याममाय राक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्सान्वितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये विश्वं विष्णुर्वशत्कारो भूतभव्यभवप्रभुः भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषसाक्षी क्षेत्रज्ञोऽक्षर एव योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवथानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवप्रभुरीश्वरः स्वयं भूष्यभुरादित्य पुष्पराक्षो महात्मनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो वरप्रभुः विश्वकर्मा मनस्वशात् हविष्यस्थविरोध्वः अग्राह्यश्वरः कृष्णो लोहिताक्षकरर्दनः प्रभुरश्रीप्रभुधाम पवित्रं मङ्गलं परम् ईशानप्राणो देशश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशरणं शर्म विश्वरेता प्रजाभवः अवसंवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषाकपिरमेयता सर्वयोगविनिश्चुतः वसुर्वसुमनाः सत्यस्समात्मातं वेदस्तमः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषकृतिः रुद्रो बहुशिरावभ्रुर्विश्वयोनिसुनिश्रवाः अमृतश्वरस्थानुर्बलारोहो महारवाः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदो वेदविकविः लोकाध्यक्षः धर्माध्यक्षकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिगः अनबोधितयोदेता विश्वयोनि पुनर्पतुः उपेन्द्रो वामनकां सुरमोघस्तुतिरुचितः अतीन्द्रसङ्ग्रह सर्वो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अवीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यः श्रीमानमेयात्मा महाद्विधुः महेश्वरो महीभसा श्रीनिवाससदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्बरिः मरीचित्रमनोहंसस्तुवर्णो भुजगोत्तमः हिरण्यनाभसुतवाः पद्मनाभप्रजापतिः अमृत्यु सर्वकृत्सिंह सन्धाता सन्धिमान्तिरः
अजो दुर्मर्शनशर्ता विशुदात्मातुरारिः गुरुर्गुरुतमोदाम सत्यपराक्रमः निमिषो निमिषत्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः प्रकाश आवर्तनो निवृतात्मा संवृत संप्रमर्दनः अह संवतको वह्निरनिरोधरणिधरः सुप्रसादप्रसन्नात्मा विश्वसृष्टिष्वभुक्तिभुः सत्कर्ता तत्कृतसाधुर्जन्म नारायणो नरः असङ्ख्येयो गणेयात्मा विष्णुकृष्णकृच्छुरिः सिद्धार्थसिद्धसङ्कल्पसिद्धिरसिद्धिसाधनः वृषा हि वृषभो विशुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविधश्रीनादरः सुभुजो दुग्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपस्थिति विषप्रकाशनः ओजतेजोद्युतिधरक्षराशात्मा प्रतापनः रुद्रस्पर्शाक्षरो मन्त्रश्चन्द्रां शुभाकारद्युतिः अमृतां शुद्धो भानुश्चरिन्दुसुरेश्वरः औषधं जगतसेतु सत्यधर्मपराक्रमः भूतभव्यभवनाथपवनपावनो नरः कामः कामकृतान्तः कामकामप्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रजिदनन्दजित् ईश्वरो विदिशस्तिशेषशिखण्डीनभुजो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राणप्राणदोबादवानुजः अवानिधिरधिशानमप्रवत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारजस्तारशूरशौरिजनेश्वरः अनुकूलशरावत्स पद्मी पद्मनिधेक्षणः पद्मनाभोलविन्दाक्ष पद्मगर्भशरीरभृत् महद्भिर्वृद्धो वृद्धात्मा महाक्षोभरुडध्वजः अतुलशरभोगीह समयज्ञो हरिहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् सविरिञ्जयः दिक्षरोरोहितो मार्गो हेतुर्दामोदरस्तः महीधरो महाभागो वेगवाननिदाशनः उद्भवः क्षोभणो देवः श्रीगर्भपरमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहः देवतायो व्यवस्थानः संस्थानस्थानरो ध्रुवः परद्धिपरमस्पष्टतुष्टकुशत्सुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुतमः वैकुण्ठपुरुषप्राणप्राणरक्षणवक्रुः हिरण्यगर्भशत्रुघ्नो व्यासो वायुवधौषधः ऋतुसुरशरकारः परमेश्वी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विसारस्थावरस्थानुप्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विन्दस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्ररे निर्नक्षत्री क्षमक्षामत्समीधनः यज्ञ इद्यो महेजस्य क्रतुः कदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतस्तुमुखस्तूक्ष्मसुघोषसुखदस्कृत् मनोहरोदितक्रोधो वीरबाहुर्विदारणः स्वापनस्वशोव्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्से रत्नगर्भोधनेश्वरः धर्मकृद्धर्मी तदक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवतिदेवि सत्त्वस्य सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरोपोपतिर्भोक्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपिन्द्रो भूरिदक्षिणः सोमभोमृतपस्तोम कुरुधि कुरुसत्तमः विजयो जय सत्यगन्धो दाशार्हतात्मताम्पतिः जीवो विनयिता साक्षी मुकुन्दो विदविक्रमः अम्भो निधिरनन्दात्मा महोदधिशयोऽन्तरः अजो महाहस्वभाव्योदिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिकविदाचार्य कृतज्ञो मेदिनीपरिः श्रीमदस्तिदशाध्यक्षो महाशुङ्गस्मृतान्तकृत् महावराहो गोविन्दस्तुषेरकनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोदितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्पराक्षो महामनाः भगवान् भगहानन्दी वनमाली हरायुधः आदित्यो ज्योतिरादित्यस्वरिषुर्जटिततमः सुधन्वाखण्डवरदुर्दारुणो द्रविणप्रदः दिविसुक्तर्वदव्यासो वाचस्पतिरयो निजः त्रितामातामगस्तामनिपाणं भेषजं धिरत् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गश्चादिदत्तश्राकुमुरकुमलेशयः गोहितोपोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तेरिवृतात्मा संक्षेप्ताक्षेमकृच्छ्यः श्रीवत्सवक्षा श्रीवास श्रीवदि श्रीवदाम्बरः श्रीनिवास श्रीनिधिश्रीविभावनः श्रीहर श्रेय श्रीमान् लोकत्रयाश्रयः पक्षस्वङ्गश्चदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सकीर्तिश्चिन्नसंशयः मुनीर्नः सर्वप्रत्यक्षुरनीतक्षाश्वरस्थिरः भूतयो भूषणो भूतिर्विशोकशोकनाशनः अतिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरशौरिशूलजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिः हरिः कामदेवः कामवारः कामीकान्तस्थिरागमः अनिर्देश्य पुरुषिष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मरुद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः सव्यसवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुदेवा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हरिः सद्गति सत्कृति सता सद्भूति तत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्तुयामुनः भूतावादो वासुदेवः सर्वासुनिलयोदनः जपः दत्वरो दुःखो दुर्धरोधावराजिनः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एवो नैकस्तवशक्तिं यतत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो बलाङ्गस्कन्दनाङ्गदी वीरः विषमशून्यो भ्रातीरजनश्चलः अमानीमानदोमान्यो लोकस्वामी त्रिलोकधृ सुमेधा मेधजोधन्यः सत्यमेधाधराधरः तेजो वृषोद्युविधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेवपात् समावर्तो निवृतात्मा दुर्जयो दुरविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकतारङ्गस्तुतन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतारमः उद्भवसुन्दरसुन्दो रत्ननाभसुलोचनः अकोवाजनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महाहरो महाकर्ता
महाभूतो महाभूतो महानिधिः कुमुदकुन्दरकुन्दपर्जन्यपावनोनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभसुभ्रतस्थितः शत्रुदिच्छत्रुलापनः न्यग्रोधोरुम्बरोषस्थशानूरान्ध्रनिषूदनः सहस्रार्थिसप्तरिक्मत्सप्तैधा सप्तवाहनः अमुदिरनभोगिन्त्यो भयकृद्भयनाशनः अणुर्गृहकृशस्थूलो गुणभृन्निर्गुणो महान् अदुरस्वदस्वास्य प्राग्वंशोवंशवर्धनः भारतसहितो योगी योगीश सर्वकामदः आश्रमश्रवणक्षामस्कुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयिरागमः अपराजितः सर्वरहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्भोध प्रियकृत्प्रीतिवर्धनः विहाय सकटिर्ज्योतिस्फुरुतिर्भुतभुक्तिभुः रविर्विरोचनः सूर्यस्सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्भिन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनातनरमः कपिलः कविरव्ययः स्वस्तिदस्वस्तिकृत्वस्ति स्वस्ति भुक्वस्ति दक्षिणः अरौद्रकुण्डलीरश्री विक्रमोदितशासनः शब्दादिकः शब्दतः स्थितिकः शर्वरीकरः अक्रूरपेशरो दक्षो दक्षिणः क्षमिनाम्बरः विद्वत्तमो वीतवयः पुण्यश्रवणकीर्तनः उत्तारणोऽतु श्रुतिः पुण्योऽतु स्वप्ननाशनः वीरः रक्षणसन्तो जीवनं पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयावहः चतुरश्रोगधीरात्मा विदिशोऽव्यादिशोदिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुदिराङ्गनः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयोधाता पुष्पहातः प्रजागरः ऊर्ध्वगतत्पठाचारः प्राणदप्रणवपनः प्रमाणं प्राणनिलय प्राणभित्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्ममृत्युजरादिकः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञकृत्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञमुख्यमन्नमन्नादयेवत आत्मयोनिस्वयञ्जातो वैखानस्सामगायनः देवकीनन्दनस्रशाक्षिणी सत्पावनाशनः शङ्खबृन्दकीटश्री शाङ्गधन्वागदाधरः रथाङ्गवाणि रक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी शङ्खीचक्रीटनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्खीचक्रीटनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इति किरीटं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामदेशेन प्रकीर्तितं यैनं शृणुयान् नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् मुक्तेहरमानवः वेदान्तको ब्रह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्योधनकबद्धस्यात् शूद्रत्वकमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थात् धीरार्थमप्नुयात् कामानवाप्नुयात् कामीभरात् धीराप्नुयात् प्रदाः भक्तिमान्यस्तदोत्थाय श्रुतिसद्गतमानरः सहस्रं वासुदेवस्य नाम्नामेन प्रकीर्तयेत् यश प्राप्नोति विपुलं याति प्राधान्यमेव च अजनां श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगातो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत धीरस्तु मुच्येदापन्नावदः दुर्गान्यनितरस्यातु पुरुषपुरुषोत्तमं सुवन्नाः सहस्रेण नित्यं भक्तितमन्वितः वासुदेवाश्रयो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजराव्याधि भयं नैवोपजायते किमं सममधीयान श्रद्धा भक्तितमन्वितः युज्येतात्मासु रक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे जौत्सचन्द्रार्कनक्षत्रं खम्दिशो भूर्महोदरिः वासुदेवस्य वीर्येण विदितानि महात्मनः सतुरासुरगन्धर्वं तयक्षोरगराक्षरं जगद्वसेव तदेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिसत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याः क्षेत्रं क्षेत्रज्ञ एव सर्वागमानामाचार प्रथमं परिकल्पितः आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयप्पितरो देवा महाभूतानि धारवः जङ्गमाजङ्गमं तेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा काङ्क्षं विद्या शिल्पादिकर्मज वेदाशस्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भूते विश्वभुगव्ययः इमं सर्वं भगवतो विष्णोर्जातेन कीर्तितं पठेद्यैच्छे पुरुषश्रेय प्राप्तुं सुखानि च विश्वेश्वरपदं देवं जगदप्रभुमव्ययं भजन्ति ये पुष्कराक्षं नरे यान्ति पराभवं ॐ नमः इति अर्जुन उवाच पद्मपत्रवितालाक्ष पद्मनाभगुरोत्तम भक्तानामनुरकानां भ्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेतेन शोकेन स्तुत एव न संशयः ॐ नमः इति व्यास उवाच वासनाद्वासुदेवस्य वादितं ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुत ॐ नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्मन्ताय सहस्रमूर्तये सहस्रपादाक्षितिरोलुवाहने सहस्रनाम्ने पुरुषाय तस्मै सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नमः इति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुधरः तत्र श्रीर्विजयो भूतिर्भुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आताविशन्नाः शिथिलाश्च धीराः घोरेषु व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।